श्री राघवेंद्र कवचम श्री अप्पणाचार्यकृत कवचम राघवेंद्रस्य यतीन्द्रस्य महात्मनः वक्ष्यामि गुरुवर्यस्य वाञ्छितार्थप्रदायकम् ऋषिरश्याप्पणाचार्यः छन्दोनुष्टुप्रकीर्तितः देवता श्रीराघवेन्द्र गुरुरिष्टार्थसिद्धये अष्टोत्तरशतं जप्यं भक्तियुक्तेन चेतसा उद्यत्प्रद्योतनद्योत भर्मकूर्मासने स्थितं येद्यखद्योतनद्योत प्रतापं राममानसं कृतकाषाय वसनं तुलसीहारवक्षसं दोर्दण्डविलसद्दण्ड कमण्डलो विराजितम् अभयेन मुद्राक्ष मालाशीलकराम्बुजम् योगीन्द्रवन्द्यपादाब्जं राघवेन्द्रगुरुं भजे शिरो रक्षतु मे नित्यं राघवेन्द्रोऽखिलेष्टदः पापाद्रिपाटने वज्रः केशान् रक्षतु मे सदा क्षमासुरगणाधीशो मुखं रक्षतु मे गुरुः हरिसेवालब्धसर्वसम्पत्पालममावतु देवस्वभावो वतु मे दृशौ तत्तप्रदर्शकः इष्टप्रदाने कल्पद्रुः श्रोत्रे श्रुत्यर्थबोधकः भव्यस्वरूपो मे नासां जिह्वां मेवतु भव्यकृत् आश्यं रक्षतु मे दुःख स्थूलसङ्घाग्रिचर्यकः सुखधैर्यादिसुगुणो भ्रुवौ मम सदावतु ओष्ठौ रक्षतु मे सर्वग्रहनिग्रहशक्तिमान् उपप्लवो ददेश्चेतुः दन्तान् रक्षतु मे सदा निरस्तदोषो मे पातु कपोलो सर्वपालकः निरवध्यमहावेशः कण्ठं मेवतु सर्वदा कर्णमूले तु प्रत्यर्थी मूकत्वाकरवाङ् मम बहुवादिजयी पातु हस्तौ सत्तत्त्ववादकृत् करौ रक्षतु मे विद्वत् परिज्ञेयविशेषवान् वाग्वैखरी भव्यशेष जयी वक्षस्थलं मम सती सन्तानसम्पत्ति भक्तिनादिवृद्धिकृत् स्तनु रक्षतु मे नित्यं शरीरावध्यहानिकृत् पुण्यवर्धनपादाब्ज अभिषेकजलसञ्चयः नाभिं रक्षतु मे पार्श्वौ द्युनदीतुल्यसद्गुणः पृष्ठं रक्षतु मे नित्यं तापत्रयविनाशकृत् कटिं मे रक्षतु सदा वन्द्या सत्पुत्रदायकः जघनं मेवतु सदा व्यङ्गस्वङ्गसमृद्धिकृत् गुह्यं रक्षतु मे पापग्रहारिष्टविनाशकृत् भक्ताघविध्वंसकर निजमूर्तिप्रदर्शकः मूर्तिमान् पातु मे रोमं राघवेन्द्रो जगद्गुरुः सर्वतन्त्रस्वतन्त्रोऽसौ जानुनी मे सद्रावतु जङ्गे रक्षतु मे नित्यं श्रीमद्वमतवर्धनः विजयीन्द्रकराब्जोत्थ सुधीन्द्रवरपुत्रकः गुल्फौ श्रीराघवेन्द्रो मे यतिराट् सर्वदावतु पादौ रक्षतु मे सर्वभयहारी कृपानिधिः ज्ञानभक्तिसुपत्रायुर्यशः श्रीपुण्यवर्धनः करपादाङ्गुलीः सर्वा ममावतु जगद्गुरुः प्रतिवादी जयस्वान्त वेदछिन्नादरो गुरुः सभावतु मे सर्वान् सर्वशास्त्रविशारदः अपरोक्षीकृतश्रीशः प्राच्यां दिशि सदावतु स दक्षिणे चावतु मां समुपेक्षितभावजः अपेक्षितप्रदाता च प्रतीच्चामवतु प्रभुः दयादाक्षिण्यवैराग्य वाक्पाटवमुखाङ्कितः सदोदीच्चामवतु मां शापानुग्रहशक्तिमान् निखिलेन्द्रियदोषघ्नो महानुग्रहकृद्गुरुः अधश्चोर्ध्वं चावतु मामष्टाक्षरामनूदितम् आत्माग्नेयाघराशिघ्नो मां रक्षतु विदिक्षु च चतुर्णां च पुमर्थानां दाता प्रातः सदावतु सङ्गं रेवतु मां नित्यं तत्त्ववित्सर्वसौख्यकृत् मध्याह्ने गम्यमहिमा मां रक्षतु महायशाः मृतपोतप्राणदाता सायाह्ने मां सदावतु वेदिस्थपुरुषोज्जीवी निशीते पातु मां गुरुः
वह्निस्तमालिकोद्धर्ता वह्नितापात् सदावतु समग्रटीका व्याख्याता गुरुर्मे विषयेवतु कान्तार्येवतु मां नित्यं भाष्यसङ्ग्रहकृद्गुरुः सुधा परिमलोद्धर्ता स्वच्छन्दस्तु सदावतु राजचोरविषव्याधि यादो वन्यं मृगादिभिः अपस्मारापहर्तारः शास्त्रवित्सर्वदावतु गतौ सर्वत्र मां पातु उपनिषदर्थकृद्गुरुः ऋग्व्याख्यानकृताचार्यः स्थितौ रक्षतु मां सदा मन्त्रालयनिवासी मां जाग्रत्काले सदावतु न्यायमुक्तावलीकर्ता स्वप्ने रक्षतु मां सदा मां पातु चन्द्रिकाव्याख्याकर्ता सुप्तौ हि तत्कृत् स्वतन्त्रदीपिकाकर्ता मुक्तौ रक्षतु मां गुरुः गीतार्थसङ्ग्रहकरः सदा रक्षतु मां गुरुः श्रीमद्वमतदुग्धाब्धि चन्द्रोऽवतु सदा नगः इति श्रीराघवेन्द्रस्य कवचं पापनाशनं सर्वव्याधिहरं सद्यः पावनं पुण्यवर्धनं य इदं पठते नित्यं नियमेन समाहितः अदृष्टिः पूर्णदृष्टिः स्यादेन मूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्ति भक्तिज्ञानाभिवृद्धिकृत् पीत्वा वारी नरो येन कवचेनाभिमन्त्रितं जहाति कुक्षिगान् रोगान् गुरुवर्यप्रसादतः प्रदक्षिणनमस्कारान् गुरोर्वृन्दावनस्य यः करोति परया भक्त्या तदेतत्कवचं पठन् पङ्गुः कुब्जश्च पौगण्डः पूर्णाङ्गो जायते ध्रुवम् शेषश्च कुष्ठपूर्वाश्च नश्यन्त्यामयराशयः अष्टाक्षरेण मन्त्रेण स्तोत्रेण कवचेन च वृन्दावने सन्निहितम् अभिषिच्य यथाविधि यन्त्रे मन्त्राक्षराण्यष्टौ विलिख्यात्र प्रतिष्ठितम् षोडशैरुपचारैश्च सम्पूज्य त्रिजगद्गुरुम् अष्टोत्तरशताख्याभिः अर्चयेत् सुकुमादिभिः फलैश्च विविधैरेव गुरोरर्चां प्रकुर्वतः नामश्रवणमात्रेण गुरुवर्यप्रसादतः भूतप्रेतपिशाचाद्याः विद्रवन्ति दिशो दश पठेदेतत्त्रिकं नित्यं गुरोर्वृन्दावनान्तिके दीपं संयोज्य विद्यावान् सभासु विजयी भवेत् राजचोरमहाव्याघ्र सर्पनक्रादिपीडनात् कवचस्य प्रभावेण भयं तस्य न जायते सोमसूर्योपरागादिकाले वृन्दावनान्तिके कवचादिकमिदं पुण्यम् अप्पणाचार्यदर्शितं जपेद्यः साधनं पुत्रान् भार्यां च सुमनोरमां ज्ञानं भक्तिं च वैराग्यं भुक्तिं मुक्तिं च शाश्वतीं सम्प्राप्य मोदते नित्यं गुरुवर्यप्रसादतः इति श्रीमदप्पणाचार्यविरचितं श्रीराघवेन्द्रकवचं सम्पूर्णं पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथः दुर्वादिद्वान्तरवये वैष्णवेन्दिवरेन्दवे श्रीराघवेन्द्रगुरवे नमो अत्यन्तदयालवे मूकोऽपि यत्प्रसादेन मुकुन्दशयनायते राजराजायते रिक्तो राघवेन्द्रतमाश्रये सर्वं श्रीकृष्णार्पणमस्तु।